श्रीगणपतिगकाराष्टोत्तरशतनामस्तोत्रं पठिस्तुन्नवारु बालसुब्रह्मण्यं कलवलपल्लि ॐ गकाररूपो गम्बीजो गणेशो गणवन्दितः गणनीयो गणो गणन्यो गणातीतसद्गुणः गगनादिकसृद्गङ्गासुतो गङ्गासुतार्चितः गङ्गाधरप्रीतिकरो गवीसोऽ गदापः गदाधरनुतो गद्यपद्यात्मककवित्वदः गजास्यो गजलक्ष्मीवान् गजवाजिरथप्रदः गञ्जानिरतशिक्षाकृद्गणितज्ञो गणोत्तमः गण्डदानाञ्चितो गन्ता गण्डोपलसमाकृतिः गगनव्यापको गम्यो गमनादिविवर्जितः गण्डदोषहरो गण्डभ्रमद्भ्रमरकुण्डलः गतागतज्ञो गतितो गतमृत्युः गतोद्भवः गन्धप्रियो गन्धवाहो गन्धसिन्दुरवृन्दगः गन्धादिपूजितो गव्यभोक्ता गर्गादिसन्नुतः गरिष्ठो गरभिद्गर्वहरो गरुळिभूषणः गविष्ठो गर्जिता गभीरहृदयो गदी गळत्कुष्टहरो गर्भप्रदो गर्भार्भरक्षकः गर्भाधारो गर्भवासिशि सुज्ञानप्रदायकः गरुत्मत्तुल्यजवनो गडध्वज वन्दितः गयेडियो गया श्राद्धफलदश्च गयाकृतिः गदाधरावतारे च गन्धर्वनगरार्चितः गन्धर्वगानसन्तुष्टो गरुडाग्रज वन्दितः गणरात्रसमाराध्यो गर्हणस्तुतिः साम्यधीः गर्ताफनाभिः गव्यूतिः दीर्घतुण्डो गभस्तिमान्

गजदिपुघ्नो गजकर्णिक गज जन्माचेता गज जन्माचेता गण्यक्ष गणर्चि गणिकनर्तन प्रीतो ग्रिय गन्धकादिरसाधीशो गणकानन्ददायकः गर्भादिजनुः हर्ता गण्डकीगाहनोत्सुकः गण्डूकृतवारासि गरिमालखिमादिदः गवाक्षवत्सौधवासि गर्भितो गर्भिणीनुतः गन्धमादनशैलाभो गण्डभेरुण्डविक्रमः गदितो गद्गदारावसंस्तुतो गदितो गद्गदारावसंस्तुतो गह्वरीपतिः गजेशाय गरीयसे गद्येड्यो गतभीः गदितागमः गर्हणीयगुणाभावो गङ्गादिकशुचिप्रदः गणनातीतविद्याश्री बलायिष्यादिकः गणनातीतविद्याश्रीबलायिष्यादिनायकः एवं श्रीगणनाथस्य नाम्ना अष्टोत्तरं शतं पठनात् श्रवणात् पुंसां श्रेयः दायकं पूजान्ते यः पठे नित्यं प्रीतः सन्तस्य विघ्नराट् यं यं कामयते कामं तं तं शीघ्रं प्रयच्छति दुर्वयाभ्यर्चयन् देवम् एकविंशतिवासरान् एकविंशतिवारं यो नित्यं स्तोत्रं पठेर्यदि तस्य प्रसन्नो सर्वान् कामान् प्रयच्छति इति श्रीगणपतिगतार अष्टोत्तरशतनामस्तोत्रम्